ॐ श्रीं ह्रीं क्लीं ग्लौं गं गणपतये नमः। वरवरद सर्वजनं मे वशमानय स्वाहा। ॐ ऐं ह्रीं श्रीं श्रीमात्रे नमः। शिवशक्त्यैकरूपिण्यै नमः। ॐ नमः शिवाय। ॐ ॐ ॐ श्रीगुरुभ्यो नमः। Mogilicherla Venugopala Dattatreya स्वामिने नमः। ॐ लक्ष्मीनारसिंहाय नमः। ॐ నరసింహదేవాయ నమః. అదృశ్య శక్తులు దుష్టశక్తుల నుండి రక్షణ కోసం నరసింహ మంత్రం. ఓం నరసింహాయ నమః. జై శ్రీ లక్ష్మీ నరసింహస్వామియే నమః. ఓం శ్రీ లక్ష్మీ నరసింహస్వామియే నమః. ఓం నమో భగవతే రౌద్రరూపాయ పింగళలోచనాయ వజ్రనఖాయ వజ్రదంశకరాళవదనాయ గార్హ్యసాహవనీయ దక్షిణాగ్యంతకరాళవక్త్రాయ బ్రహ్మరాక్షస సంహరణాయ ప్రహ్లాదరక్షక సంభోద్భవాయ ఓం హ్రౌం హ్రీం హ్రూం హ్రైం హ్రౌం రహ హన హన దహ దహ ఘేం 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 వజ్రనృసింహాయ ఆత్మరక్షకాయ ఆత్మమంత్ర ఆత్మయంత్ర ఆత్మతంత్ర రక్షణాయ ఓం ఓం లాం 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 శ్రీవీరప్రళయకాలనృసింహాయ రాజభయ చోరభయం దుష్టభయం సకలభయం ఉచ్చాటనాయ ఓం క్లాం క్లీం క్లూం క్లైం క్లౌం క్లహ వజ్రదంశ్రాయ సర్వశత్రూన్ బ్రహ్మాగ్రహాన్ పిశాచగ్రహాన్ శాఖినీగ్రహాన్ ధాకినీగ్రహాన్ మారయ మారయ కీలయ కీలయ ఛేదయ ఛేదయ యత్మలాం చూరయ లపమలం చూరయ శవమలం చూరయ అర్వమలం చూరయ అవమలం చూరయ ఓం క్లాం క్లీం క్లూం క్లైం క్లౌం క్లహ లాం లాం లం శ్రీవీరనృసింహాయ ఇంద్రదిశం బంధ బంధ వజ్రనఖాయ అగ్నిదిశం బంధ బంధ జ్వాలావక్త్రాయ యమదిశం బంధ బంధ కరాళదంశ్రాయ నైరుతోదిశం బంధ బంధ పింగళాక్షాయ వరుణదిశం బంధ బంధ ఊర్ధ్వనఖాయ వాయవ్యదిశం బంధ బంధ నీలకంఠాయ కుబేరదిశం బంధ బంధ జలత్కేశాయ ఈశానీం దిశం బంధ బంధ ఊర్ధ్వబాహవే ఊర్ధ్వదిశం బంధ బంధ ఆధారరూపాయ పాతాళదిశం బంధ బంధ కనకశ్యప సంహరణాయ ఆకాశదిశం బంధ బంధ ఉగ్రదేహాయ అంతరిక్షదిశం బంధ బంధ భక్తజనపాలకాయ సంభోద్భవాయ సర్వదిశం బంధ బంధ ఘాం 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 ఘేం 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 ఘోం ఘోం ఘోం. घैं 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 घौं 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 गहः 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 शाकिनीग्रहं डाकिनीग्रहं ब्रह्मराक्षसग्रहं सर्वग्रहान् बालग्रहं भूतग्रहं प्रेतग्रहं पिशाचग्रहं ईरकोटयोगग्रहं वैरिग्रहं कालपापग्रहं मध्यवीरग्रहं कूष्माण्डग्रहं मलभक्षकग्रहं रक्तदुर्गग्रहं निशानदुर्गग्रहं कामिनीग्रहं मोहिनीग्रहं छेदिग्रहं छिन्दिग्रहं क्षेत्रग्रहं मूकग्रहं ज्वरग्रहं सर्वग्रहं ईश्वरदेवताग्रहं कालभैरवग्रहं वीरभद्रग्रहम् अग्निदिग्यमदिग्रहं सर्वदुष्टग्रहान् नाशय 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 भूतप्रेतपिशाचग्रहान् नाशय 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 ब्रह्मराक्षसग्रहान् छेदय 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 सर्वग्रहान् निर्मूलय निर्मूलय निर्मूलय। ॐ नमो भगवते वीरनृसिंहाय वीरदेवतायै ग्रहं करालग्रहं दुष्टदेवताग्रहम् उग्रग्रहं कालभैरवग्रहं रणग्रहं दुर्गाग्रहं प्रलयकालग्रहं महाकालग्रहं योगग्रहं भेदग्रहं शङ्किनीग्रहं महाबाहुग्रहम् इन्द्रादिदेवताग्रहं खण्डय खण्डय खण्डय। ॐ नमो भगवते करालदंष्ट्राय किन्नर किंपुरुष गरुड गन्धर्व विद्याधरान् दिशोग्रहान् स्तम्भय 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 गदाधराय शङ्खचक्रशाङ्गधराय आत्मसंरक्षणाय छेदिन् अनन्त कण्ठ हिरण्यकशिपुसंहरणाय ब्रह्मा प्रह्लादवरप्रदाय देवताप्रतिपालकाय रुद्रसखाय रुद्रमुखाय सम्भोद्भवाय नारसिंहाय ज्वालादाहकाय महाबलाय श्रीलक्ष्मीनृसिंहाय योगावताराय योगपावनाय परां छेदय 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 भार्गवक्षेत्रपीठभोगानन्द सर्वजनग्रजित ब्रह्मरुद्रादिपूजित वज्रनखाय ऋग्यजुस्सामाधर्वणवेदप्रतिपालनाय ऋषिजनवन्दिताय दयाम्बुधे लं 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 श्रीनृसिंहाय घें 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 कुरु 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 क्षं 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 मां रक्ष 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 हुं हुं फट् स्वाहा। ॐ ॐ श्रीनृसिंहाय नमः। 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 ॐ श्रीनृसिंहाय। అదృశ్య శత్రు రక్షణ కోసం మంత్రం. ఓం నృసింహాయ నమః. ఓం ఆం హ్రీం శ్రౌం క్లౌ క్రౌం హ్రూం ఫట్. ఓం ఆం హ్రీం శ్రౌం క్రౌం హ్రూం ఫట్. ఓం ఆం హ్రీం శ్రౌం క్రౌం హ్రూం ఫట్. ఓం నమో భగవతే సుదర్శన నృసింహాయ మమ విజయరూపే కార్యే జ్వల జ్వల ప్రజ్వల ప్రజ్వల అసాధ్యమేన కార్యం శీఘ్రం సాధయ సాధయ ఏనం సర్వప్రతిబంధకేభ్యః సర్వతో రక్ష రక్ష హుం ఫట్ స్వాహా. అభయాత్మని భూయిష్టాః. ఓం సౌం. ఓం ఆం హ్రీం సౌం క్రౌం హ్రౌం ఫట్. ఓం నమో భగవతే సుదర్శన నృసింహాయ మమ విజయరూపే కార్యే జ్వల జ్వల ప్రజ్వల ప్రజ్వల అసాధ్యమేన కార్యం శీఘ్రం సాధయ సాధయ ఏనం సర్వప్రతిబంధకేభ్యః సర్వతో రక్ష రక్ష హుం ఫట్ స్వాహా. అభయాత్మని భూయిష్టాః. ఓం సౌం. ఓం ఆం హ్రీం సౌం క్రౌం హ్రౌం ఫట్. ఓం ఆం హ్రీం శ్రౌం క్రౌం హ్రూం ఫట్. ఓం నమో భగవతే సుదర్శన సింహాయ మమ విజయరూపే కార్యే జ్వల జ్వల ప్రజ్వల ప్రజ్వల అసాధ్యమేన కార్యం శీఘ్రం సాధయ సాధయ ఏనం సర్వప్రతిబంధకేభ్యः సర్వతో రక్ష రక్ష హుం ఫట్ స్వాహ. అభయాత్మని భూయిష్ఠా. ఓం ఠౌం. ఓం ఆం హ్రీం శ్రౌం శ్రౌం క్రౌం హ్రౌం ఫట్. ఓం ఆం హ్రీం శ్రౌం క్రౌం హ్రూం ఫట్. ఓం ఆం హ్రీం శ్రౌం క్రౌం హ్రూం ఫట్. ఓం ఆం హ్రీం శ్రౌం క్రౌం హ్రూం ఫట్. ఓం నమో భగవతే తుభ్యం పురుషాయ మహాత్మనే హర్యద్భుతసింహాయ బ్రహ్మణే పరమాత్మనే. ఓం నమో భగవతే తుభ్యం పురుషాయ మహాత్మనే హర్యద్భుతసింహాయ బ్రహ్మణే పరమాత్మనే. ఓం నమో భగవతే తుభ్యం పురుషాయ మహాత్మనే హర్యద్భుతసింహాయ బ్రహ్మణే పరమాత్మనే. ఓం ఆం హ్రీం శ్రౌం క్రౌం హ్రూం ఫట్. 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 ఓం ఓం హ్రీం శ్రౌం క్రౌం హ్రూం ఫట్. ఓం ఓం హ్రీం శ్రౌం క్రౌం హుం ఫట్. ఓం ఓం హ్రీం శ్రౌం క్రౌం హ్రూం ఫట్. ఓం నమో భగవతే తుభ్యం పురుషాయ మహాత్మనే హర్యద్భుతసింహాయ బ్రహ్మణే పరమాత్మనే. ఓం ఉగ్రం ఉగ్రం మహావిష్ణుం సకలాధారం సర్వతోముఖం నృసింహం భీషణం భద్రం మృత్యుం మృత్యుం నమామ్యహం. ఓం ఉగ్రం ఉగ్రం మహావిష్ణుం సకలాధారం సర్వతోముఖం నృసింహం భీషణం భద్రం మృత్యుం మృత్యుం నమామ్యహం. ఓం ఉగ్రం ఉగ్రం మహావిష్ణుం సకలాధారం సర్వతోముఖం నృసింహం భీషణం భద్రం మృత్యుం మృత్యుం నమామ్యహం. ఓం నరసింహాయ నమః. ఓం. नरसिंहाय नमः। यस्य अभवत् भक्तजन आर्तिहरितो यस्य अभवत् भक्तजन आर्तिहन्तो पितृत्वं मन्येषु अविचार्यतूर्णं स्तम्भे अवतारतम् अनन्यलभ्यं लक्ष्मीनृसिंहं शरणं प्रपद्ये। ॐ लक्ष्मीनरसिंहाय नमः। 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 ॐ नारसिंहाय विद्महे मकामहानखाय धीमहि तन्नो नृसिंहः प्रचोदयात्। ॐ वज्रनखाय विद्महे दीर्घदंष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात्। ॐ वज्रनखाय विद्महे तीक्ष्णदंष्ट्राय धीमहि तन्नो नारसिंहः प्रचोदयात्। ॐ नमस्ते नरसिंहाय गण्डभेरुण्डरूपिणे नमस्ते व्याघ्ररूपाय सर्वदुःखनिवारिणे नमो वानररूपाय सर्वशत्रुविनाशिनि नमो वराहरूपाय सर्वसम्पत्प्रदायिनि नमस्ते अश्ववक्त्राय सर्वविद्याप्रदायिनि नमो गरुडरूपाय दुष्टपन्नगहारिणि नमो भल्लूकवक्त्राय शत्रुस्तम्भनकारिणि अष्टास्य गण्डभेरुण्डरूपाय अग्निप्रभाय च कल्पान्तकालनिर्घोषगर्जितायोग्ररूपिणि 32कोटिहस्ताय 32आयुधधारिणि नमो नमस्ते रणसिंहरूपा नमो नमस्ते जयसिंहरूपा नमो नमस्ते रणसिंहरूपा नमो नमस्ते जयसिंहरूपा नमो नमस्ते रणसिंहरूपा नमो नमस्ते जयसिंहरूपा। ॐ लक्ष्मीनरसिंहाय नमः। ॐ लक्ष्मीनरसिंहाय नमः। ॐ लक्ष्मीनरसिंहाय नमः। ॐ लक्ष्मीनरसिंहाय नमः। ॐ सौं नरसिंहै नमो नमः। ॐ सौं नरसिंहै नमो नमः। ॐ सौं नरसिंहायै नमः। ॐ नरसिंहै नमः। ॐ नरसिंहै नमः। ॐ नरसिंहै नमः। ॐ नरसिंहै नमः। ॐ सौं नरसिंहै नमः। ॐ सौं नरसिंहै नमः। ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नरसिंहं भीषणं भद्रं मृत्युं मृत्युं नमाम्यहम्। उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नरसिंहं भीषणं भद्रं मृत्युं मृत्युं नमाम्यहम्। उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नरसिंहं भीषणं भद्रं मृत्युं मृत्युं नमाम्यहम्। उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नरसिंहं भीषणं भद्रं मृत्युं मृत्युं नमाम्यहम्। उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नरसिंहं भीषणं भद्रं मृत्युं मृत्युं नमाम्यहम्। उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नरसिंहं भीषणं भद्रं मृत्युं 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 नमाम्यहम्। ॐ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखम्। उग्रं वीरं ज्वलन्तं सर्वतोमुखं नरं सर्वतोमुख ज्वलन्तं सर्वतोमुखं नरसिंहं भीषणं भद्रं मृत्युं मृत्युं नमाम्यहम्। उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नरसिंहं भीषणं भद्रं मृत्युं मृत्युं नमाम्यहम्। उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नरसिंहं भीषणं भद्रं मृत्युं मृत्युं नमाम्यहम्। उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नरसिंहं भीषणं भद्रं मृत्युं मृत्युं नमाम्यहम्। उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नरसिंहं भीषणं भद्रं मृत्युं मृत्युं नमाम्यहम्। उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नरसिंहं भीषणं भद्रं मृत्युं मृत्युं नमाम्यहम्। उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नरसिंहं भीषणं भद्रं मृत्युं मृत्युं नमाम्यहम्। ॐ ॐ ह्रीं श्रौं क्रौं ह्रूं फट्। ॐ ॐ ह्रीं श्रौं क्रौं ह्रूं फट्। ॐ ॐ ह्रीं श्रौं क्रौं ह्रूं फट्। लोका समस्ता सुखिनो भवन्तु। लोका समस्ता सुखिनो भवन्तु। लोका समस्ता सुखिनो भवन्तु। ఓం శాంతి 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 స్వస్తి. ఈ మంత్రాలను ఉదయం, మధ్యాహ్నం, సాయంత్రం మీకు వీలున్నప్పుడల్లా వింటున్నట్లయితే, రోజు వింటున్నట్లయితే అదృశ్య శత్రువుల నుండి, దుష్ట శత్రువుల నుండి, దురితాల నుండి తప్పించుకొని సుఖంగా ఆయురారోగ్య ఐశ్వర్యాభివృద్ధి కలుగుతుంది. కాబట్టి సుఖంగా జీవించవచ్చు. కాబట్టి ఈ మంత్రాలను ప్రతివారు విని ఆయురారోగ్య ఐశ్వర్యాభివృద్ధులు నొందుగాక, శత్రు నివారణముగాక. శుభం భూయాత్.